गुरुरेव गतिः गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोर्मतिरस्ति गुरौ मम पाहि गुरो गुरुरेव गतिः गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोर्मतिरस्ति गुरौ मम पाहि गुरो गुरुरेव गतिः गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोर्मतिरस्ति गुरौ मम पाहि गुरो वक्रतुंड महाकाय कोटिसूर्यसमप्रभा अविघ्नं कुरु मे देव सर्वकार्येषु सर्वदा हयग्रीव हयग्रीव हयग्रीवेति यो वदेत् तस्य निस्सरते वाणी जह्नुकन्याः प्रवाहवत्। राम राम राम। I welcome you all to the class of Learn to Chant Vishnu Sahasranama Stotram. Today we shall be having a revision of all the shlokas. Vihan, screen drishyate va? Astu. Om Shuklambaradharam Vishnum शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। Vihan, continue. नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषं पराशरात्मजं वन्दे शुकतातं तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे। श्रीवैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाप्यभाषत। युधिष्ठिर उवाच किमेकं दैवतल्लोके किं वाप्येकं परायणं स्तुवन्तः कङ्कमर्चन्तः प्राप्नुयुर्मानवाः शुभं को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुः जन्म संसारबन्धनात्। श्रीभीष्म उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन् नमस्यंश्च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखातिगो भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं
लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैर्नरः सदा परमय्यो महत्तेजः परमय्यो महत्तपः परमय्यो महद्ब्रह्म परमय्यः परायणं पवित्राणां पवित्रयो मङ्गलानां च मङ्गलं दैवतं दैवतानां च भूतानां यो व्ययः पिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोनुष्ठुप् तथा देवः भगवान् देवकीसुतः अमृतांशोद्भवो बीजं शक्तिर्देवकीनन्दनः त्रिसामाहृदयन्तस्य शान्त्यर्थे विनियुज्यते विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् ओमस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो किञ्चित् निधानतया ॐ अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप् श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतांशोद्भवो भानुरिति बीजं देवकीनन्दनसृष्टेति शक्तिः उद्भवः क्षोभणो देव इति परमो मन्त्रः शङ्खभिन्नन्दकी चक्रीति कीलकं शार्ङ्गधन्वा गदाधर इत्यस्त्रं रथाङ्गपाणिरक्षोभ्य इति नेत्रं त्रिसामासामगः सामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुः सुदर्शनः काल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानं श्रीमहाविष्णुप्रीत्यर्थे सहस्रनामपारायणे विनियोगः ध्यानं क्षीरोदन्वत्प्रदेशे शुचिमणिविलसत्सैकते मौक्तिकानां मालाक्लृप्तासनस्थस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्दीनः पुनीयादरिनलिनगदा शङ्खपाणिर्मुकुन्दः विहान् एकवारं निधानतया वदतु ध्यानं क्षीरोदन्वत्प्रदेशे शुचिमणिविलसत्सैकते मौक्तिकानां मालाक्लृप्तासनस्थस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्दीनः पुनीयादरिनलिनगदा शङ्खपाणिर्मुकुन्दः भूः पादौ यस्य नाभिर्वियदसुरनिलश्चन्द्रसूर्यौ च नेत्रे कर्णावाशाशिरोद्यौर्मुखमपि दहनो यस्य वास्तेयमब्धिः अन्तस्थं यस्य विश्वं सुरनरखगो भोगिगन्धर्पदैत्यैः चित्रं रम्यते त्रिभुवनवपुषं विष्णुमीशं नमामि ॐ नमो भगवते वासुदेवाय शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिहृद्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं
मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्पलोकैकनाथं नमस्तमस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्यामम् आयताक्षमलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये हरिः ॐ विश्वस्मै नमः। धन्यवादाः। विश्वस्मै नमः। विश्वं विष्णुर्वषट्कारः भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावः भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदान्नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशर्वशिवस्थाणुः भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो हृषीकेशः पद्मनाभोमरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्थविष्ठस्थविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णः लोहिताक्षः प्रतर्दनः प्रभूतस्त्रिककुब्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणः ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भः माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेताः प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषा कपिरमेयात्मा सर्वयोगविनिसृतः वसुर्वसुमनः सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षः वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुः विश्वयोनिःशुचिश्रवाः अमृतः शाश्वतस्थाणुः वरारोहो महातपाः सर्वगः सर्वविद्भानुः विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गः वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षः धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दंष्ट्रश्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः
प्रांशुः अमोघः शुचिरूर्जितः अतीन्द्रः सङ्ग्रहः सर्गः धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायः महोत्साहो महाबलः महाबुद्धिर्महावीर्यः महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् अमेयात्मा महादृधृक् महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धः सुरानन्दः गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषस्रग्वी वाचस्पतिरुदारधीः अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः अहः संवर्तको वह्निः अनिलो धरणीधरः सुप्रसादप्रसन्नात्मा विश्वधृग्विश्वभुग्विभुः सत्कर्ता सत्कृतः साधुः जह्नुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृषा हि वृषभो विष्णुः वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः ऋद्धस्पष्टाक्षरो मन्त्रः चन्द्रांशुर्भास्करद्युतिः अमृतांशूद्भवो भानुः शशबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृद्युगावत्तः नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजितनन्तजित् इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपान्निधिरधिष्ठानम् अप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दधरो धुर्यः वरदो वायुवाहनः वासुदेवो बृहद्भानुः आदिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अनुकूलः शतावर्तः
पद्मी पद्मनिभेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्धिरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यः लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गः हेतुर्दामोदरः सहः महीधरो महाभागः वेगवानमिताशनः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परर्धिः परमस्पष्टः तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरतः मार्गो नेयो नयोनयः वीरः शक्तिमतां श्रेष्ठः धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नः व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षः विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशः महाभोगो महाधनः अनिर्विण्णस्थविष्ठो भूः धर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्री क्षमः क्षामः समीहनः यज्ञयुज्यो महेज्यश्च क्रतुः सत्रं सताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरोजितक्रोधः वीरबाहुर्विदारणः स्वापनस्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुग्धर्मकृद्धर्मी सदसत्क्षरमक्षरम् अविज्ञाता सहस्रांशुः विधाता कृतलक्षणः गभस्तिनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवः देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपोऽमृतपः सोमः पुरुजित् पुरुषत्तमः विनयो जयः सत्यसन्धः दाशार्हः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भोनिधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महार्हः स्वाभाव्यः जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षः महाशृङ्गः कृतान्तकृत् महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनः
गुप्तश्चक्रगदाधरः वेधास्वाङ्गोजितः कृष्णः दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वाखण्डपरशुः दारुणो द्रविणप्रदः दिवस्पृक् सर्वदृग्व्यासः वाचस्पतिरयो निजः त्रिसामा सामगः साम निर्वाणं भेषजं भिषक् सन्न्यासकृच्छमः शान्तः निष्ठा शान्तिः परायणम् शुभाङ्गः शान्तिदः स्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमतां वरः श्रीदश्रीश श्रीनिवासः श्रीनिधिः श्रीविर्भावनः श्रीधर श्रीकर श्रेयः श्रीमाल्लोकत्रयाश्रयः स्वक्षस्वङ्गशतानन्दः नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्न संशयः उदीर्णः सर्वतश्चक्षुः अनीशः शाश्वतस्थिरः भूषयो भूषणो भूतिः विशोकः शोकनाशनः अर्चिष्मानर्चितः कुम्भः विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः कालनेमिनिः वीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपालः कामी कान्तः कृतागमः अनिर्देश्य वपुर्विष्णुः वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरः वसुरेता वसुप्रदः वसुप्रदो वासुदेवः वसुर्वसुमना हविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूता वासो वासुदेवः सर्वासुनिलयो नलः दर्पः दर्पदो दृप्तः दुर्धरोतापराजितः विश्वमूर्तिर्महामूर्तिः दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः एकोनैकः सवः किं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथः माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गः वराङ्गश्चन्दनाङ्गदी वीरः विषमः शून्यः घृताशीरचलश्चलः
अमानी मानदो मान्यः लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजो वृषोद्युतिधरः सर्वशस्त्रभृतां वरः प्रग्रहो निग्रहो व्यग्रः नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुः चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावः चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गः दुरावासो दुरारिः शुभांगो लोकसारंगः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दः रत्ननाभः सुलोचनः अर्को वाजसनः शृङ्गी जयन्तः सर्वविज्जयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाह्रदो महागर्तः महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनोऽनिलः अमृतांशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः न्यग्रोधोदुम्बरोऽश्वत्थः चाणूरान्ध्रनिषूदनः सहस्रार्चिः सप्तजिह्वः सप्तैधाः सप्तवाहनः अमूर्तिरनघोचिन्त्यः भयकृद्भयनाशनः अणुर्बृहत्कृशस्थूलः गुणभृन्निर्गुणो महान् अधृतस्वधृतस्वास्यः प्राग्वंशो वंशवर्धनः भारभृत्कथितो योगी योगीशः सर्वकामदः आश्रमश्रमणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदः दण्डो दमयितादमः अपराजितः सर्वसहः नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्होर्हः प्रियकृत्प्रीतिवर्धनः विहाय सगतिर्ज्योतिः सुरुचिर्हुतभुग्विभुः रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः. I hope everybody practiced until here. We shall take a few questions. One is very fast. Yeah, Vihan was a little fast. Hope it was fine later on. Yeah. Now I think the participants can raise your hands. We can have a quick revision session. Jyoti Mantri. विश्वस्मै नमः। विश्वं विष्णुर्वषट्कारः
भूतभव्यभवत् प्रभुः भूतकृद्भूतभृद्भावः भूतात्मा भूतभावनः। धन्यवादः। Sorry for that. Next, Bhuvaneshwari. राम राम। बुधात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च। धन्यवादाः। Small correction. Parama gatihi. Ga is alpa prana there, not mahaprana. अस्तु। धन्यवादाः। Padmakshi. नमस्ते। योगो योगविधान्नेता प्रधानः पुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः। उत्तमं। धन्यवादाः। धन्यवादः। नेक्स्ट शाम्भवी। सर्वशिवस्थानुः भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः। उत्तमं। धन्यवादाः। नेक्स्ट ज्योति। राम राम विद्या। राम। स्वयंभुशम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः। उत्तमं। तत्र स्वयंभूः भा इस् दीर्घ भूः, not स्वयंभू. Small correction. Swayam, and it is son. Swayambhushambhu. Is it Swayambhuhu or is it Swayambhushambhuradityah. We join it there. Yeah. Okay. Can I repeat once more? Yeah, sure. Swayambhushambhuradityah Pushkaraksho Mahaswanaha Anadhi Nithano Dhata Vidhata Dhaturuttamah. Dhanyavadaha. Okay. I request whoever chances are done to please lower your hands down so that the others get chance. Thank you. Okay. Premaj. अप्रमेयो ऋषिकेशः पद्मनाभो मरः प्रभुः विश्वकर्मा मनुत्वष्टा स्तविष्टस्तविश्रो ध्रुवः स्थविष्ठस्थविरो ध्रुवः. स्तविष्टस्तविरो ध्रुवः. धन्यवादाः. धन्यवादः. नेक्स्ट मधुबाला. राम राम राम। अग्राह्य शाश्वत कृष्णः लोहिताक्ष प्रतर्दनः प्रभूतस्त्रिककुर्भा प्रभूतस् please let me know this. प्रभूतस्त्रिककुब्धाम. प्रभूतस्त्रिककुब्धाम. After ku it is ba and then dha. So prabhutasтрikakubdhama.
Bhama. Yeah. Badhama. Okay. Yeah. Prabhuta Trikakudha. Trikakudhama. Pavitram. Prabhutasтрикакубдhama. Prabhutasтрikakudhama. Yeah. Dhama. Half ba and full dha. Yeah. Yeah, yeah. Prabhutasтрikakudhama. Dhama. Yeah. Sorry. No problem. Pavitram Mandalam Param. Pavitram Dhanyavada. Mangalam Param. Yeah. Prabhutasтрikakudhama. Yeah. Pavitram Mangalam Param. Dhanyavadaha. Dhanyawada. R. Krishnan. राम राम Ram Ram. ईशान प्राणद प्राणः ज्येष्ठ श्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भः माधवो मधुसूदनः. Uttamam. Please concentrate on the Mahapranas a bit. That's all. It has to be a little more stressed. That's all. ओके Yeah. धन्यवादः. Next, Sarita. Yeah, hi, namaste. Ishwaro Vikrami Dhanvi Medhavi Vikramah Kramah Anuttamo Duradharshah Kratagyah Kratiratmavan. Uttamam. Dhanyavadaha. Next, Kirtana. Ram Ram Bhagini. Ram Ram. Suresha Sharanam Sharma Vishwaretha Praja Bhavaha Aha Samvatsaro Vyalaha Pratyaya Sarvadarshanaha. Uttamam. Dhanyavad. Dhanyavadaha. Next, Indrani. अजः सर्वेश्वरः सिद्धः सिद्धः सर्वादिरुच्युतः वृषा कपिरमेयात्मा सर्वयोगा विनस्पृतः. There it is Ajas Sarveshwara Siddhaha Dha Mahaprana and Siddhis Sarvadi Rachyutaha. Achyutaha in the end. Please concentrate on the Mahapranas a bit. And in the end it is Sarva Yoga Vinisritaha. Okay. Would you want to repeat it again? Yes. Okay. अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वातिरच्युतः वृषा कपिरमेयात्मा सर्वयोगा विनस्रुतः. Vinisritaha. विनिसृतः. Yeah. विनिसृतः. Dhanyavadaha. I request others to go on mute. Thank you. Thank you. Next, Ramachandran. Ramachandran. Astu. Lasya. वसुर्वसुर्मना सत्यः समात्मा संमितः समः अमोघ पुण्डरीकाक्षः वृषकर्मा वृषाकृतिः. Uttamam. Dhanyavadaha. Next, Shyamala. Namaste, madam. Ram Ram Ram. Rudro Bahushira Babruhu Vishwayonih Shuchishravaha Amruta Shashvatasthanuhu Vararoho Mahatapaha. Uttamam. Dhanyavadaha. Next, Venkateshwara Rao.
सर्वगः सर्वविद्भानुः वत्सेनो जनार्दनः वेदो वेदव्यङ्गः वेदाङ्गो वेदवित् कविः उत्तमम् धन्यवादाः दिव्या तन्त्री लोकाध्यक्षः सुराध्यक्षः धर्माध्यक्षकृताकृतः चतुर्विभुवः चतुर्दंश्चतुर्भुजः क्षम्यतां can others please go on mute thank you can you please repeat it again लोकाध्यक्षः धर्माध्यक्षकृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दंश चतुर्भुजः धन्यवादाः नेक्स्ट साई सुलोचना राम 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 ब्राजिष्णुर् भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उत्तमं धन्यवादाः नेक्स्ट रामनाथन राम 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 उपेन्द्रो वामन प्रांशुः अमोघ शुचिरूर्जितः अतीन्द्र संकरक सर्गः धृतात्मा नियमो यमः उत्तमं धन्यवादाः नेक्स्ट भार्गवी हर्सूर वेद्यो वैद्य सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायः महोत्साहो महाबलः उत्तमं there please stress on the Mahaprana a little bit madhavo madhuhu okay धन्यवादाः नेक्स्ट रमेश महाबुद्धिर्महावीर्यः महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् अमेयात्मा महादृधृक् उत्तमं there vapush shriman you can join it and tell it while you're telling अनिर्देश्य वपुः श्रीमान् अमेयात्मा महादृधृक् धन्यवादाः नेक्स्ट नटराज नायर राम राम महेश्वासो महीभर्ता श्रीनिवासः सतांगतिः अनिरुद्धः सुरानन्दः गोविंदो गोविदाम्पतिः उत्तमं धन्यवादः धन्यवादाः नेक्स्ट सुनीता मरीचि धर्मनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः it is Marichir Damano Hamsaha not Dharmano it is Marichir Damano Hamsaha next Shivalingam अमृता यूः सर्वज्ञ सिंहः संदुता संदिमान् सिद्धिरः अजो दुर्मशः शास्ता विशुद्धात्मा
Surariha. Can I just teach it once again? You can repeat it once. Amrityu sarvadriksimhaha. Amrutyas. It is Amrityuhu. Amrityuhu sarvadriksimhaha. Amrutyuhu sarvadik simhaha. Sandhata sandhiman sthiraha. Sandata sandiman stiraha. Ajo durmarshanaha. Ajo durmashanaha. Shasta. Shasta. Vishrutatma surariha. Vishutatma surariha. Please practice. Dhanyavadaha. Dhanyawad. Next, Annie Mary. नमस्ते Namaste. गुरुर्गुरुतमो धाम सत्य सत्य पराक्रमः निमिषो निमिषस्रग्वी वाचस्पतिरुदारधीः. Uttamam. Dhanyavadaha. धन्यवादः. Shobhalata. अग्रणी राम राम महोदय. अग्रणी ग्रामणी श्रीमान् न्यायो नीता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षा सहस्रपात्. Tatra Agranir Gramani Shriman. The Rakara was missing. Okay. Agranir Gramani Shriman. Yeah. Okay. Dhanyavad. Next, Srilata. आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः अहः संवर्तको वह्निः अनिलो धरणीधरः. Uttamam. Dhanyavadaha. Krishna Prasad. नमस्ते भगिनी. Namaste. सुप्रसाद प्रसन्नात्मा विश्वदृक् विश्वभुक् विभुः सत्कर्ता सत्कृतः साधुः जह्नर्नारायणो नरः. Uttamam. Dhanyavadaha. Next, Shubhangi. Shubhangi. Can you hear me? Yeah. Asankhyo Asankhyeyo prameyatma vishishtashishtakritchuchihi siddhartas siddha sankalpaha siddhidas siddhi sadhanaha. Uttam. Dhanyavadaha. Next, Sheila Swaminath. वृषाही वृषभो वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः. Uttamam. Dhanyavadaha. Next, Mala Dasgupta. राम राम.
Can you hear me? Yeah, I can. शुभजो दुर्धरो बाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः क्षिपिपिष्टप्रकाशनः। उत्तमम्, धन्यवादाः। सुजाता भट्ट। धन्यवादः। ओजस् तेजो द्युतिधरः प्रकाशात्मा प्रतापनः रुद्धास्फष्टाक्षरो मन्त्रः चन्द्राशुर्भा भास्करद्युतिः। चन्द्रांशुर्भास्करद्युतिः। चन्द्रांशुर्भास्करद्युतिः। उत्तमम्, धन्यवादः। धन्यवादाः। सरयु। राम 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 राम। अमृतांशुद्भवो भानु शशिबिन्दुः सुरेश्वरः औषधं जगतस्तेतुः सत्यधर्मपराक्रमः। तत्र अमृतांशूद्भवो भानुः, शू दीर्घादर, and then it is shashabinduhu, not shashibinduhu, it is shashabinduhu. शशबिन्दुः। अमृतांशुद्भवो भानुः शशबिन्दुः सुरेश्वरः औषधं जगतस्तेतुः सत्यधर्मपराक्रमः। धन्यवादाः। धन्यवादः भगिनी। नेक्स्ट सीतु लक्ष्मी मुरली। भूतभव्य भवन्नादः भवन पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदप्रभुः। Please concentrate on the Mahapranas here. It is Bhuta Bhavya Bhavannathaha and then Kama Prada Prabhuhu. भूतभव्य भवन्नाथः। Okay. Yeah. धन्यवादाः। Next, Naina. युगादिकृद् युगावर्तः नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित्। उत्तमम्, धन्यवादाः। राज चित्रा। राम राम राम। राम राम राम। इष्टो विशिष्टस्तिष्ठेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकर्ता विश्वबाहुर्महीधरः। उत्तमम्। Please concentrate on the Mahapranas a bit. Okay, thank you. धन्यवादाः। Next, चित्रा सुंदर। अच्युत प्रतिथ प्राणः प्राणदो वासवानुजः। What is this? Can you get that? Apam nidhiradhishtanam. Okay. Apam nidhiradhishtanam apramat pratishit. How's that? Apramattah pratishtitah. Apramattah pratishtitah. Is that how it is? Pratishtitah. Okay. Pratishtitah. Pratishtitah. Can I say that again, please? Yeah. Achyuta pratitha pranaha pranado vasavanujaha apanidhiradhishtanam. Apanidhiradhishtanam apramattah pratishtitah. Thank you.
धन्यवादाः। नेक्स्ट शीला। स्कन्दधरोद्धुर्यः वरदो वायुवाहनः वासुदेवो बृहद्भानुः आदिदेवः पुरन्दरः। उत्तमं। तत्र बृहद्भानुः, which one? वासुदेवो बृहद्भानुः। वासुदेवो बृहत्। ओके, धन्यवादः। नेक्स्ट कपिल। अशोकस्तारनत्सारः शूरः शौरिर्जनेश्वरः अनुकूलः सदावर्तः बद्मी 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 बद्मनिमेषणः। पद्मी पद्मनिभेक्षणः। नेक्स्ट नेहा। Can you hear me? हाँ, sure. पद्मनाभो रविन्दाक्षः पद्मगर्भः शरीरभृत शरीरभृत महर्दिरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः। Again, please concentrate on the Mahapranas a bit. धन्यवादः। Next, Amit Jinda. अतुलः शरभो भीमः सम्यज्ञो हविर्हरिः सर्वलक्षणलक्षण्यः लक्ष्मीवान् समितिञ्जयः। समितिञ्जयः। अस्तु, धन्यवादाः। Hope all of you got a chance today. Could you please recite this one, 39th one? 39th one. हाँ। अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यः लक्ष्मीवान् समितिञ्जयः। धन्यवादः। हाँ, धन्यवादः। Vidya, can I have class on Wednesday? We'll have a class on Wednesday, right? Yes, we will have a class on Wednesday. Okay, and can you request Vihan to go a little slower because sure. Because sure. he's very proficient, but we are, for us it is little fast. Yeah, sure, we'll do that. Okay, thank you very Yeah, much. Bhagini, I actually missed my chance since my mic was not working. Can I get a chance to chant one shloka? Okay. The last one for the day we'll have. Yeah. Bhiksharo rohito margaha heturdamodaras saha mahidharo mahabhagaha vegavanamitashanah. Dhanyawad. Okay, with that we'll end today's class. Sarve bhavantu sukhinah, sarve santu niramayaah, सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी देशोऽयं क्षोभरहितः ब्राह्मणाः सन्तु निर्भयाः स्वस्तिः प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीमहीषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु। धन्यवादाः। We'll meet in the next class. Ram Ram Ram. धन्यवाद धन्यवाद थैंक यू धन्यवाद भाई। थैंक यू।